अन्तुवो जलदश्यामाः सार्ङ्गज्याघातकर्कशाः त्रैलोक्यमण्डपस्तम्भाः चत्वारो हरिबाहवः। एतत् सिद्धं यत् यदा मुख्यार्थबाधः भवति, मुख्यार्थस्य सम्बन्धः भवति, रूढिः प्रयोजनं वा भवति, तदा मुख्यार्थ भिन्नः अर्थः येन व्यापारेण शब्दः प्रतिपादयति स व्यापारः लक्षणा उच्यते। असौ व्यापारः वस्तुतः अर्थनिष्ठः अस्ति, किन्तु शब्दे आरोपितः वर्तते। स व्यापारः यः कश्चिदपि भवेत् इति यत् पदेन सूचितम्। अनेन लक्षणा विषये लक्षणा स्वरूप विषये यावन्ति मतानि सन्ति तावतां यथासंभवं संग्रहः अपि सूचितः। तत्र शास्त्रेषु लक्षणा स्वरूप विषये एतानि मतानि सन्ति। शक्य संबंधा लक्षणा अभिधेया बिना भूत प्रतीतिः अभिधेयेन संबद्धस्य अर्थस्य उपस्थितिः लक्षणा इति। एवं स्वबोध्य संबंधः लक्षणा इति। गंभीरायां नद्यां घोषः इत्यादौ केवल गंभीरापदस्य केवल गंगापदस्य च गंभीर नदी तटे लक्षणा स्वीकर्तुं न शक्यते। अतः गंभीरा नद्याम् इति पदसमूहेन बोध्यः यः अर्थः गंभीर नदी रूपः तस्य संबंधः तटे अस्ति, अतः लक्षणा भवति। अथवा एतादृशे स्थले नदी पदमेव गंभीर नद्याः बोधकं भवति, तत्र गंभीरा इति पदं तात्पर्यग्राहकं भवति इति अनेके विचाराः यत्र प्रवर्तन्ते। किन्तु मम्मटेन सामान्येन एतत् प्रतिपादितं यत् मुख्यार्थबाधादि हेतुकः मुख्यार्थ संबद्धार्थ विषयक बोधजनकः आरोपितः शब्द व्यापारः लक्षणा भवति। एवं कारिकार्थं निरूप्य इदानीं वृत्तिग्रन्थः निरूप्यते। तत्र रूढ़िवशात् अनादि प्रयोग प्रवाह परंपरा रूप प्रसिद्धि वशात् यत्र लक्षणा भवति तस्य उदाहरणं दत्तम् अस्ति कर्मणि कुशलः इत्यादौ।
कर्मणि कुशलः। इदं वाक्यं तदा प्रयुक्तं यदा कश्चित् पुरुषः सर्वाणि कर्माणि सम्यक् प्रतिपादयति, सिद्धिपर्यन्तं कर्म प्रापयति। अत्र कुशलपदस्य व्याकरणशास्त्रबोधितः वाच्यार्थः वर्तते कुशग्राहिरूपः। यः कुशान् लाति स कुशलः। यः यागादि कर्मसु कुशान् लाति, यतो हि यागादि कर्मसु कुश नामकस्य घास विशेषस्य, यागीय घास विशेषस्य आवश्यकता भवति। तो कुशान् लाति इति कुशलः। कुशान् इति उपपदपूर्वकात् ला धातोः कर्तरि अण् प्रत्ययः भवति, तदा कुशलः इति शब्दः संपद्यते। यथा कुंभं करोति इति कुंभकारः। अत्र तु अण् प्रत्ययः न संभाव्यते, यतो हि ला इति आकारान्तः धातुः वर्तते। अतः आतोनुपसर्गे कः इति क प्रत्ययः अत्र ग्राह्यः। शक्तिग्राहकेषु व्याकरणं प्रथमं वर्तते। अतः व्याकरणेन कुशलपदस्य शक्तिः कुशग्राहिरूपे अर्थे बोध्यते। अतः कुशलग्राही रूपः अर्थः अत्र मुख्यार्थः वर्तते। अस्य अर्थस्य कर्मपदवाच्यार्थेन यत् किंचित कर्मरूपेण संबंधः बाधितः भवति। कर्मपदं हि यत्र यत् किंचित कार्यबोधकं, न तु यागरूपम् एव कर्म अत्र बोधयति। अतः मुख्यार्थबाधः जातः। तो कुशलपदस्य मुख्यार्थः यः वर्तते कुशग्राही रूपः, स प्रत्यक्षादि प्रमाणेन तत्र विरुद्धः वर्तते। यतो हि यत्किंचित् कार्ये उद्दिश्यमानः बोध्यमानः पुरुषः कुशान् न लाति। अतः मुख्यार्थबाधे सति लक्षणया अत्र दक्षरूपः अर्थः गृह्यते। अयं पुरुषः सर्वविधे कर्मणि दक्षः वर्तते इत्यर्थः। कुशग्राही रूपः अर्थः वाच्यार्थः। एवं दक्ष रूपः अर्थः अत्र लक्ष्यार्थः वर्तते। अनयोः
संबंधः वर्तते समान धर्म प्रयोज्यम सादृश्यम। यतो हि कुशग्राही यः पुरुषः भवति स विवेचकः भवति, तस्मिन् विवेकः भवति। अन्यथा यत्र नानाविधाः घासाः भवन्ति तत्र कुशघासः कः वर्तते इति स एव ज्ञातुं प्रभवति। यः अन्येभ्यः घासेभ्यः पृथक रूपेण कुशनामकं घासं ज्ञातुं प्रभवेत्, स विवेचकः भवति। एवं कुशः कथम उत्खातनीयः, अन्यथा कुशोत्पाटने कुशोत्खनने हस्तक्षतमपि संभाव्यते। किंच सर्वे कुशाः प्रायेण कर्मणि ग्राह्याः न भवन्ति। यदा कुशोत्पाटनी अमावास्या भवति तदानीमेव कुशाः उत्पाट्यन्ते। एवं च आवर्षं तत्र यागादि कर्मसु उपयुज्यन्ते। अतः कदा कुशोत्पाटनस्य कालः भवति, कथं कुशाः उत्पाटनीयाः उत्खननीयाः इति विचारः कुशग्राही रूपे पुरुषे भवति। एवं यः पुरुषः दक्षः भवति तत्रापि विवेकः भवति, तत्रापि विवेचकत्वं भवति कि इदं कार्यं कथं केन केन उपायेन फलपर्यन्तं प्रापनीयम् इत्यादि विवेकः भवति। विवेचकत्वं विना कश्चिदपि स्वकर्म सफलं विधातुं न प्रभवति। अतः विवेचकत्वादिरूपः धर्मः कुशग्राहिणी अपि वर्तते, एवं च दक्षे पुरुषेपि भवति। अतः विवेचकत्वादि साधारण धर्म प्रयोज्यः सादृश्य रूपः संबंधः अपि यत्र वर्तते। कुशल पदस्य दक्ष रूपे अर्थे प्रयोगः कदा जातः इति केनचित् वक्तुं न शक्यते। कुशल शब्दस्य दक्ष रूपे अर्थे रूढ़िः प्रसिद्धिः अनादिः वर्तते। अतः अनादि प्रयोग प्रवाह परंपरा जा वर्तते, प्रयोग परंपरा जा वर्तते, सा प्रसिद्धा अस्ति। अतः रूढ़ी अपि वर्तते। एवं कुशल पदस्य कुशग्राहित्व रूपः दर्भग्रहण रूपः यः अर्थः वर्तते तस्य कर्मपद बोध्ये सकले कर्मणि अयोगः भवति। संबंधः
न संभवति। अतः विवेचकत्वादौ संबंधे सति। विवेचकत्वं संबंधः वर्तते। विवेचकत्व प्रयोज्यं सादृश्यं यत्र वस्तुतः अस्ति अतः लक्षणया कुशग्राही रूपः अर्थः बोध्यते। एवं कुशलपदस्य मुख्यार्थः कुशग्राही रूपः सोऽर्थः अनुपपन्नः सन् दक्ष रूपम अर्थम बोधयति। एवं कुशग्राही रूपः यः मुख्यार्थः तस्यैव व्यापारः लक्षणः वर्तते। किंतु अयं व्यापारः अर्थगतः व्यापारः कुशलपदे आरोपितः वर्तते। स्वाश्रय बोधकत्वेन स्वाश्रय वाचकत्वेन कुशग्राही रूपः अर्थः स्वपदेन ग्राह्याया लक्षणायाः आश्रयः वर्तते। अतः अर्थद्वारा लक्षणायाः आश्रयः शब्दोऽपि भवति। एवं कुशलपदस्य लक्ष्यार्थः दक्षः वाच्यार्थः कुशग्राही रूपः अस्ति। अत्र साहित्य दर्पणकारः वदति यत् कुशल शब्दस्य दक्ष रूपः अर्थः वाच्यः एव वर्तते न तु लक्ष्यः। यतो हि कृति कुशल इत्यपि इति कोशः अमरकोशः कुशलपदस्य शक्तिम् एव दक्ष रूपे अर्थे बोधयति। अमरकोशे दक्ष शब्दस्य पर्याय रूपेण कुशल शब्दः पठितः वर्तते। अतः कोशरूपं शक्तिग्राहकं प्रमाणं कुशल शब्दस्य शक्तिं संकेतं वा दक्ष रूपे अर्थे ग्राहयति। अतः कुशलपदस्य मुख्यार्थः एव वर्तते दक्ष रूपः अर्थः। तस्य अत्र कर्मपदबोध्येन सकलेन कर्मणा अन्वयः बाधितः नास्ति। अतः रूढेः या लक्षणा भवति तो रूढिमूलाया लक्षणाया उदाहरणं कुशलपदं भवितुं नार्हति। यद्यपि यत्र व्याकरणेन कुशग्राही रूपः एव अर्थः कुशलपदस्य वर्तते, वाच्यः अर्थः स वर्तते इति व्याकरणेन बोध्यते। कोशेन तु दक्षरूपः अर्थः संकेतितः अस्ति, वाच्यः अस्ति इति बोध्यते। एवं शक्तिग्राहक व्याकरणस्य शक्तिग्राहक कोशस्य च अत्र विरोधः वर्तते। तर्हि किं ग्राह्यम्? तो मम्मटेन व्याकरणमेव
शक्तिग्राहकेषु बलीयस्त्वेन स्वीकृतम्। व्याकरणं शक्तिग्राहकेषु प्रथमतया पठितं वर्तते, अतः कुशग्राह्यरूपः एव अर्थः तस्य मुख्यः अस्ति इति स्वीकृत्य उदाहृतम्। किन्तु साहित्यदर्पणकारः कोशमेव, यतो हि कोशः रूढम् अर्थं बोधयति, लोकप्रसिद्धम् अर्थं बोधयति, अतः तस्यैव कोशस्यैव प्राबल्यं स्वीकृत्य दक्षरूपः एव अर्थः मुख्यार्थत्वेन स्वीकृतः अस्ति। पुनश्च साहित्यदर्पणकारः अत्र वदति, व्याकरणेन बोधितः अर्थः शब्दस्य व्युत्पत्तेः निमित्तं भवति। एवं प्रसिद्धः अर्थः यः भवति स तु शब्दस्य प्रवृत्तिनिमित्तं भवति। व्युत्पत्तिनिमित्तम् अर्थे कदाचित् भवति, किन्तु प्रवृत्तिनिमित्तं सदा भवति। यथा गोशब्दस्य गोत्वं वर्तते प्रवृत्तिनिमित्तं, तो गवी गोत्वं तावत् तिष्ठति यावत् गो व्यक्तिः तिष्ठति। यावत् गो व्यक्तेः तद्गो व्यक्तेः जीवनकालः। तस्यां व्यक्तौ नष्टायां व्यक्त्यन्तरे च गोत्वस्य उपलब्धिः भवति। गो शब्दस्य प्रवृत्तिनिमित्तं वर्तते गमनक्रिया। गमेर्डोस् इति उणादिसूत्रं वर्तते। गम धातु गमनक्रियां बोधयति, दोष प्रत्ययः कर्तृरूपम् अर्थं बोधयति। तर्हि गोपदस्य अर्थः जातः गमनकर्ता। एवं गोपदस्य गमनकर्तृत्वरूपः अर्थः गोशब्दस्य व्युत्पत्तेः निमित्तं वर्तते। तो गमनकर्तृत्वं गवी सदा न भवति। यावत् गो व्यक्तिः जीवति तावत् तत्र गमनकर्तृत्वमेव न भवति। यतो हि गौः शेते अपि, तो शयनकाले तत्र गमनकर्तृत्वं नास्ति, किन्तु गोत्वं तत्र शयनकालेपि गोव्यक्तेः शयनकालेपि तिष्ठति। एवं अन्यद् व्युत्पत्तिनिमित्तं भवति, अन्यच्च प्रवृत्तिनिमित्तं भवति। अतः गो शब्दस्य गमनकर्तृत्वरूपः यः अर्थः वर्तते स व्याकरणेन योगशक्त्या बोधितः अस्ति। तो गो शब्दे योग शक्तिः अस्ति। प्रकृति प्रत्यय योगेन गम इति प्रकृतेः दोष इति प्रत्ययस्य च योगेन तत्र गमनकर्तृत्वरूपः अर्थः बोधितः भवति। एवं तत्र समुदाय शक्तिः अपि वर्तते, रूढ़ि शक्तिः अपि तत्र वर्तते।
तेन गोत्वरूपः अर्थः गोशब्देन प्रतिपाद्यते। अतः नियमः वर्तते यत् रूढ़िः योगापहारिणी। यस्मिन् शब्दे रूढ़िः भवति एवं योगशक्तिः अपि भवति, तत्र रूढ़िः एव प्रबला भवति, योगशक्तिः दुर्बला भवति। अतः योगार्थेन विशिष्टः रूढ़ार्थः एव तत्र वाच्यत्वेन स्वीक्रियते। यथा पंकज शब्दे योग शक्ति अपि वर्तते। पंकज शब्दे ही पंक इति उपपदम् अस्ति, जन इति धातुः वर्तते, ड इति प्रत्ययः वर्तते। एतेषाम् उपपद धातु प्रत्ययानां योगेन पंकजनी कर्ता इति रूपः अर्थः समुल्लसति बोधितः भवति। एवं पंकजनन कर्ता रूपः योगार्थः वर्तते। पुनः रूढ़ी शक्त्या यत्र कमल रूपः अर्थः बोध्यते, यत्र पद्मत्वं कमलत्व जातिः, स एवार्थः रूढ़ी शक्त्या बोध्यते। एवं अत्र पंकज पदम पंकजनी कर्तृत्व रूपम अर्थम पद्मत्व रूपम अर्थम च एकस्मिन्नेव पद्मरूपे अर्थे बोधयति। अर्थात पंकजनी कर्तृत्व विशिष्टम कमलम एव अत्र गृह्यते। पंकज शब्दस्य योगार्थमात्रे प्रयोगः अभिधया कर्तुं न शक्यते, शक्त्या कर्तुं न शक्यते। यतो हि स योगार्थः रूढ़ार्थेन विशिष्टः वर्तते। यत्र तु पंकजं कुमुदम् इति वाक्यं प्रयुज्यते, तत्र तु रूढ़ार्थः यः वर्तते पद्मत्वं तत्र बाधितं वर्तते कुमुदे। अतः लक्षणया तत्र योगार्थमात्रस्य बोधः कि पंकजनी कर्तृ भिन्नं कुमुदम् इति बोधः। अर्थात कुमुदे पंकजनी कर्तृत्वस्य बोधः लक्षणया तत्र भवति। तो रूढ़ी योगापहारिणी इति नियमः वर्तते। तथैव कुशलपदे योगशक्त्या लभ्यः कुशग्राही रूपः अर्थः भवतु नाम, किन्तु अत्र रूढ़ी वर्तते। तो रूढ़ी शक्त्या बोध्यः अर्थः अत्र दक्ष रूपः एव अर्थः वर्तते। अत्र कोशोपि प्रमाणं तत्र अस्ति। एवं कुशलपदस्य यदि लक्ष्यार्थः क्वचित् ग्राह्यः, तर्हि लक्ष्यार्थः कुशग्राही रूपः एव अर्थः भविष्यति। दक्ष रूपः अर्थस्तु वाच्यः एव वर्तते। यथा पंकज शब्दस्य कमल रूपः एव अर्थः वाच्यः अस्ति। क्वचित् यदा अयम् अर्थः बाधितः भवति तदा पंकजनी कर्तृरूपः एव अर्थः
गृह्यते यत्र कुमुदादौ अन्वयः विवक्षितः भवति पंकजं कुमुदम् इत्यादौ तत्र लक्षणया। तथैव अत्र कुशलशब्दस्य कुशग्राहीरूपः अर्थः लक्षणया स्वीकर्तुं शक्यते। एवं दक्षरूपः एव अर्थः अत्र वाच्यत्वेन स्वीकरणीयम्, अर्थः स्वीकरणीयः। अतः कुशलपदस्य दक्षरूपः अर्थः अत्र लक्ष्यः वर्तते इति मम्मटेन यदुक्तं तत्समीचीनं नास्ति इति साहित्यदर्पणकारस्य मतं वर्तते। एवं टीकाकार काव्यप्रकाशस्य टीकाकाराः केचन पूर्वपक्षरूपेण साहित्यदर्पणकारस्य मतम् उपस्थापयन्ति, किन्तु अत्र सिद्धान्तयन्ति यत् कुशलशब्दस्य कुशग्राहीरूपः एव अर्थः अत्र वाच्यत्वेन स्वीकरणीयः। तत्र गौः शेते इति साहित्यदर्पणकृता यदुक्तं कि यत्रापि लक्षणायाः प्रसंगः स्यात्, यदि योगार्थः एव वाच्यार्थः भवेत् तत्शयनकाले गमनाभावेन गौः शेते इत्यत्रापि गोशब्दस्य लक्षणा स्वीकरणीया। तत्र उच्यते सिद्धान्तरूपेण यत् गोशब्दः उणादि प्रत्ययेन व्युत्पादितः अस्ति। तो उणादि प्रत्ययैः व्युत्पादिताः शब्दाः अव्युत्पन्नाः अपि स्वीक्रियन्ते, किन्तु पाणिनिसूत्रेण साक्षात् ये शब्दाः व्युत्पाद्यन्ते, यथा पाचकादयः कुम्भकारादयः, ते तु यौगिकाः इति वक्तुं शक्यन्ते। किंच गोशब्दस्य गमनकर्तरि कुत्रापि प्रयोगः नास्ति। गमनकर्तृरूपे अर्थे मुख्यार्थे गोशब्दस्य प्रयोगः कुत्रचिदपि न लभ्यते, किंतु कुशलपदस्य प्रयोगः कुशग्राहीरूपे अर्थे याज्ञिक व्यवहारे समुपलभ्यते। अतः कुशलशब्दस्य कुशग्राहीरूपः अर्थः कदाचित् प्रसिद्धः आसीत्। कुशग्राहीरूपेऽपि अर्थे कुशलशब्दस्य प्रयोगः कदाचित् भवति स्म, किन्तु कालक्रमेण प्रयोग प्रवाहे कुशग्राहीरूपः अर्थः तस्य लुप्तः विस्मृतः, दक्षरूपः एव अर्थः प्रसिद्धः। अतः दक्षरूपे अर्थे कुशलपदस्य रूढि एव अस्ति, किन्तु गोशब्दस्य गमनकर्तरि केवले गमनकर्तरि प्रयोगः क्वचित् न लभ्यते। अतः दृष्टान्तवैषम्यं वर्तते, विषम उपन्यासः अत्र अस्ति।
एवं राजा शब्दः अस्ति। इदानीं यः कश्चिदपि प्रशास्ति स राजा इति उच्यते। वस्तुतः राजन् पदस्य वाच्यार्थः क्षत्रियः आसीत्, प्रशासकः क्षत्रियः आसीत्। किंतु क्षत्रिय रूपः अर्थः कालक्रमेण विस्मृतः। अतः राजशब्दस्य रूढिः प्रशासक मात्रे जाता। अतः यः कश्चिदपि राजा इति शब्देन उच्यते। अतएव राजेति पदे क्षत्रिय भिन्ने प्रयुज्यमाने राजेत्यादि पदे निरूढैव लक्षणा मुकुलभट्टेन अभिधावृत्तमातृकायां स्वीकृता वर्तते। तो यथा राजन्निति शब्दस्य क्षत्रिये प्रयोगः पूर्वम् आसीत्, तथैव कुशलशब्दस्यापि प्रयोगः कुशग्राह्यरूपेति अर्थे आसीत्, किन्तु परंपरया प्रयोग प्रवाह परंपरया सोऽर्थः विस्मृतः। अतः कुशलशब्दस्य व्याकरणबोध्यः व्याकरणेन संकेतितः अर्थः कुशग्राह्यरूपः अर्थः अत्र कर्मणि कुशलः इति वाक्ये बाधितः अस्ति। अतः लक्षणा स्वीकृता। एवं रूढेः या लक्षणा भवति तस्याः उदाहरणं कर्मणि कुशलः इति दत्तम्। प्रयोजनवत्याः लक्षणायाः प्रयोजनमूलायाः लक्षणायाः उदाहरणं गंगायां घोषः इति तु प्रसिद्धमेव वर्तते। अत्र गंगापदस्य प्रवाहविशेषः मुख्यार्थः। गंगायां घोष इति शब्दप्रमाणेन घोषाधिकरणत्वं प्रवाह विशेषे बोध्यते, किंतु प्रत्यक्षादि प्रमाणेन घोषाधिकरणत्वं प्रवाह विशेषे न उपलभ्यते। अतः मुख्यार्थस्य अन्वयः अत्र विवक्षितः यः अन्वयः वर्तते तटप्रतियोगिकः सोऽन्वयः अत्र बाधितः भवति। ततः सामीप्य संबंधेन अत्र तटरूपः अर्थः उपस्थाप्यते। अतः प्रयोजनवती लक्षणा यत्र भवति प्रयोजनं वर्तते प्रवाहगतं यत् शैत्यपावनत्वादि वर्तते तस्य तटे बोधनम् अभीप्सितं वर्तते कि शैत्यपावनत्वादि विशिष्टे तटे घोषः वर्तते, घोषे शैत्यं पावनत्वं च वर्तते इति। शैत्यपावनत्वादि रूपः अर्थः तटगतत्वेन प्रत्यक्षादि प्रमाणेन सिद्धः नास्ति। अनेन शब्द प्रमाणेनैव
शैत्यपावनत्वादि रूपः अर्थः तटे बोध्यते। अतः तटे शक्य प्रवाह विशेष रूपार्थनिष्ठ शैत्यपावनत्वादीनां धर्माणां बोधनम् अत्र लक्षणायाः प्रयोजनं भवति। एतदेव प्रयोजनं बोधयितुं वक्ता तटगतं यत् वर्तते घोषाधिकरणत्वं तद्घोषाधिकरणत्वं प्रवाहे आरोप्य गंगायां घोषः इति वदति। एवं वृत्तिग्रन्थस्य अयम् अभिप्रायः वर्तते। अत्र पुनः वृत्तिग्रन्थे अस्ति मुख्येन अमुख्यः अर्थः बोध्यते। तो मुख्येन अर्थात मुख्यः यः कुशग्राही रूपः अर्थः अस्ति, मुख्यः यः प्रवाह रूपः अर्थः वर्तते, तेन प्रवाह रूपेण अर्थेन कुशग्राही रूपेण अर्थेन च अमुख्यः मुख्यार्थ संबद्धः लक्ष्यः दक्ष रूपः अर्थः कुशग्राही रूपः अर्थश्च बोध्यते। अतः ग्रन्थः इदानीम् अवलोकनीयः भवति। कर्मणि कुशलः इत्यादौ दर्भग्रहणाद्ययोगात् दर्भस्य कुशस्य ग्रहणादेः अयोगात् मने संबंधाभावात् अर्थात मुख्यार्थ बाधे सति गंगायां घोषः इत्यादौ च गंगादीनां घोषाद्याधारत्वा संभवात् घोषादीनाम् आधारत्वस्य असंभवः अस्ति, यतः मुख्यार्थबाधः वर्तते इति मुख्यार्थस्य बाधे सति। मुख्यार्थस्य बाधे अर्थात मुख्यार्थान्वयस्य बाधे सति। तत्रापि कः अन्वयः? यः तात्पर्य विषयः अन्वयः वर्तते, तस्य बाधे सति प्रमाणान्तरेण प्रत्यक्षादिना विरोधे सति। विवेचकत्वादौ कर्मणि कुशलः इत्यत्र विवेचकत्वादि रूपे, सामीप्ये च गंगायां घोषः इत्यत्र सामीप्ये च संबंधे सति रूढितः रूढि इति पदस्य रूढितः इति पदस्य व्याख्यानं वर्तते प्रसिद्धेः। तथा गंगा तटे घोषः, यदि गंगा तटे घोषः कह यदि इति उच्यते तर्हि प्रवाहस्य संबंधमात्रं तटे प्रतीयते। प्रवाहगत धर्मस्य शैत्यपावनत्वादेः तटे निश्चयेन प्रतीतिः भवितुं नार्हति। किंतु यदा गंगात्वेनैव तटस्य बोधः विधीयते तदा तु तत्र प्रयोजनस्य सिद्धि भवति। गंगा तटे घोष इत्यादेः प्रयोगात् येषां शैत्यपावनत्वादीनां तथा
तथा अर्थात तटगतत्वेन लक्ष्यार्थनिष्ठत्वेन प्रतिपत्तिः प्रतीतिः न भवति। तेषां पावनत्वादीनां धर्माणां तथा प्रतिपादनात्मनः प्रयोजनाच्च। तथा अर्थात तटगतत्वेन तटे एते पावनत्वादयः धर्माः सन्ति इति तटनिष्ठत्वेन यत् प्रतिपादनं वर्तते, बोधनं वर्तते, तत् बोधनम् एव आत्मा स्वरूपं वर्तते यस्य। तस्मात् तथा प्रतिपादनात्मनः प्रयोजनाच्च, प्रयोजनं वर्तते तथा प्रतिपादनम्। शक्य प्रवाहादिगतानां पावनत्वादि धर्माणां तटगतत्वेन प्रतिपादनं बोधनम् एव प्रयोजनं वर्तते इति प्रयोजनाच्च। वृत्तिग्रन्थे एतावत् यावत् कारिकायां मुख्यार्थवादः यः उक्तः स व्याख्यातः, तद्योगे इति पदेन मुख्यार्थयोगः यः उक्तः स व्याख्यातः। एवं रूढितः प्रयोजनात् इति पदद्वयमपि व्याख्यातम्। कारिकायाः पूर्वार्धनिष्ठाः ये शब्दाः सन्ति तेषाम् अर्थः एतावत् यावत् प्रतिपादितः। उत्तरार्धे वर्तते अन्योर्थो लक्ष्यते यत्सा। तो केन लक्ष्यते तर्हि उच्यते मुख्येन, कुशग्राही रूपेण मुख्येन एवं च प्रवाह रूपेण मुख्येन अमुख्यः अर्थः लक्ष्यते, बोध्यते। यत्, तो यत् इत्यस्य व्याख्यानं पृथक् रूपेण न कृतम्। कारिकायां यत् इति पदं वर्तते तत् यथावत् अत्र स्थापितम्। अतः यया वृत्त्या बोध्यते इत्यपि अर्थः कर्तुं शक्यते। यः व्यापारः बोधयति, तो यत् इत्यनेन यः व्यापारः विवक्षितः। अत्र पूर्वं प्रतिपादितं यत् लक्ष्यते इत्यत्र प्रयोजक कर्तृव्यापारे वर्तते निच प्रत्ययः। तर्हि अर्थः भवति यत् मुख्येन अर्थेन बोध विषयी क्रियते। तो यत् इत्यस्य संबंधः केन कर्तव्यः तर्हि काव्य प्रकाशस्य व्याख्यातारः केचन मीमांसकाः अपि सन्ति, यथा गोकुलनाथ उपाध्यायाः, विवरण टीकाकाराः ये सन्ति। ते वदन्ति यत् मीमांसक मते फलं भवति धात्वर्थः, अतः लक्ष्य धातोः अर्थः वर्तते ज्ञानम्।
प्रत्ययार्थ तत्र वर्तते व्यापारः। तो व्यापारेण सह यदा अन्वयः यत् शब्दस्य क्रियते तदा यत् शब्दः प्रथमान्तत्वेन स्वीकरणीयः। एवं यद् भवतु तर्हि मुख्येन अमुख्यः अर्थः लक्ष्यते बोध्यते, अर्थात मुख्यार्थनिष्ठः मुख्यार्थबाधादि हेतुकः मुख्य संबद्धार्थ बोधजनकः यह वर्तते व्यापारः स व्यापारः मुख्यार्थनिष्ठः वर्तते। किंतु स व्यापारः शब्द व्यापारः उच्यते आरोपितः व्यापारः, यतो हि अर्थगतः अयं व्यापारः शब्दे तु आरोपितः। तो शब्द व्यापारः अयम् आरोपितः अस्ति। तो लक्षणा रोपिता क्रिया इति यत् मूले उक्तम् तद् विषये यत्र प्रतिपादितम्। अयम् आरोपितः यः व्यापारः वर्तते तस्य व्यापारस्य शब्दनिष्ठस्य लक्षणा व्यापारस्य विषयः यः भवति, अर्थात अनेन व्यापारेण बोध्यः यः अर्थः भवति स कीदृशः भवति तर्हि उच्यते सान्तरार्थनिष्ठः। अंतर शब्दस्य अर्थः अस्ति व्यवधानम्। तो अंतरेण व्यवधानेन सह यह वर्तते स सान्तरः। एवं सान्तर शब्दे बहुव्रीहि समासः वर्तते, तेन सहेति तुल्ययोगे इति सूत्रेण। तो सान्तरः अर्थात व्यवहितः यह वर्तते अर्थः। तन्निष्ठः व्यापारः अर्थात तद विषयकः व्यापारः। निष्ठ शब्देन अत्र विषय इति ग्राह्यम्। विषयता संबंधेन यः व्यापारः सान्तरे अर्थे तिष्ठति। तदि व्यवधानं केन भवति? तो मुख्यार्थेन। गंगायां घोषः इत्यत्र गंगापदस्य श्रवणेन पूर्वं प्रवाहरूपः अर्थः प्रतीयते। तदनन्तरं मुख्यार्थबाधादौ सति तटरूपस्य अर्थः प्रतीयते। एवं तटरूपस्य अर्थस्य या प्रतीतिः भवति, एवं प्रवाहरूपस्य शक्यार्थस्य या प्रतीतिः भवति, तन्मध्ये मुख्यार्थबाध प्रतीत्या संबंध प्रतीत्या रूढ़ि प्रयोजन प्रतीत्या च व्यवधानं भवति। शब्द ज्ञानं पूर्वं भवति। तो गंगा पद ज्ञानात् परं शक्यार्थस्य वाच्यार्थस्य प्रवाहस्य प्रतीतिः, मुख्यार्थबाधस्य प्रतीतिः, संबंधस्य प्रतीतिः एवं रूढ़ि प्रयोजनयोः प्रतीतिः इति मन्ये चतस्रिभिः प्रतीतिभिः लक्ष्यस्य तटस्य प्रतीतिः व्यवहिता भवति। अतः सान्तरः अर्थः शक्यार्थादि प्रतीत्या व्यवहितः यः वर्तते तटादि रूपः अर्थः तन्निष्ठः तद्विषयकः व्यापारः
लक्षणा उच्यते। एवं अव्यवहितार्थ विषयकः शब्दे वर्तमानः साक्षात् वर्तमानः व्यापारः अभिधा भवति। यतो हि गंगायाम् इति पदप्रतीतेः अनन्तरं शक्यार्थस्यैव प्रवाहविशेषस्यैव प्रतीतिः भवति। शान्तरः मुख्यार्थप्रतीत्यादि व्यवहितः यः अर्थः वर्तते, व्यवधानयुक्तः यः अर्थः वर्तते, लक्ष्यः अर्थः तद्विषयकः व्यापारः अस्ति लक्षणा इत्यर्थः। एवं कर्मणि कुशलः इत्यत्रापि कुशलः इति पदस्य यदा प्रतीतिः भवति, ज्ञानं भवति, श्रवणं भवति, तदनन्तरं कुशग्राही रूपः यः अर्थः तस्य प्रतीतिः। रूढ़िस्थले तु तथा वक्तुं न शक्यते, यतो हि साक्षात् तत्र तस्य प्रतीतिः भवति, रूढ़ार्थः विस्मृतः भवति। किन्तु तत्रापि शक्यार्थः यः भवति, कुशग्राही रूपः अर्थः, स तु कदाचित् आसीत् इति ये शब्दव्युत्पत्तिं जानन्ति तेषां बुद्धौ कुशग्राही रूपोऽपि अर्थः तत्र प्रतीतः भवति। ये गाढ़तर व्युत्पत्त्या गाढ़तर व्याकरण ज्ञानेन मसृणी कृतान्तःकरणाः सन्ति, तेषां बुद्धौ कुशग्राही रूपोऽपि अर्थः प्रतीतः भवति। अन्ये तु दक्ष रूपम् एव अर्थं गृह्णन्ति, किन्तु तत्रापि तु शक्यार्थस्य व्यवधानं वर्तते इति वक्तुं शक्यते।